काशेदं नरं मन्त्रं नरसिंहं ध्यानमाचरे तस्य रोगाः नश्यन्ति एतस्य मोक्षसम्भवा स्वाहा इदं नरसिंहाय इदं नमः किमत्र मौनुक्तेन नरसिंहः सदशो भवेत् मनसा चिन्तितं यत्तु सच्चाप्नोत् संशयं स्वाहा इदं नरसिंहाय इदं नमः गर्जयन्तं गर्जयन्तं जगुजपटलं स्फोटयन्तं हरन्तं दीप्यन्तं तापयन्तं दिवुदितं क्षेपयन्तं क्षिपन्तं स्वाहा इदं नरसिंहाय इदं नमः क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं वरन्तं दीक्षन्तं दोणयन्त्रं करणिकर्षते दिव्यसिंहं नमामि स्वाहा इदं नरसिंहाय इदं नमः। नरसिंह महामंत्र के द्वारा 11 बार आहुति देंगे। खत्म हो गया। उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहं स्वाहा इदं नरसिंहाय इदं नमः। उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहं स्वाहा इदं नरसिंहाय इदं नमः। ओम उग्रं वीरं महाविष्णु जलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहं स्वाहा इदं नरसिंहाय इदं नमः। उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नरसिंहं